ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಹ್ರೀಂಕಾರ ವೇದೋಪನಿಷಧೇ ನಮಃ. ಶ್ರೀಮದ್ದೇವಿ ಭಾಗವತ ಮಹಾಪುರಾಣ ಮೂಲ ಪಾರಾಯಣಂ ಸ್ಕಂದಂ 4 ಅಧ್ಯಾயம் 2. ಓಂ ನಮಃ ಚಂಡಿಕಾಯೈ ಸೂತೋವಾಚ ಏವಂ ಪೃಷ್ಠಪುರಾಣಜ್ಞೋ ವ್ಯಾಸಸ್ಯ ಸತ್ಯವತಿ ಸುತಃ ಪರೀಕ್ಷಿತಸುತಂ ಶಾಂತಂ ತಥೋ ವೈ ಜನಮೇಜಯಂ ಉವಾಚ ಸಂಶಯಚ್ಛೇದ್ರು ವಾಕ್ಯಂ ವಾಕ್ಯವಿಶಾರದಃ. ವ್ಯಾಸೋವಾಚ ರಾಜನ್ ಕಿಮೇತತ್ ವಕ್ತವ್ಯಂ ಕರ್ಮಣಾಂ ಗಹನಾ ಗತಿಃ ದುರ್ಜ್ಞೇಯ ಕಿಲ ದೇವಾನಾಂ ಮಾನವಾನಾಂ ಚ ಕಾಕತಾ ಯಥಾ ಸಮುತ್ತಿತಂ ಚೈದತ್ ಬ್ರಹ್ಮಾಂಡಂ ತ್ರಿಗುಣಾತ್ಮಕಂ ಕರ್ಮಣೈವ समुत्पत्तिः सर्वेषां नात्र संशयः अनादिनिधना जीवाः कर्मबीजसमुद्भवाः. नानायोनिषु जायन्ते म्रियन्ते च पुनः पुनः कर्मणा रहितो देह संयोगो न कदाचन शुभाशुभैस्तथा मिश्रैः कर्मभिर्वेष्टितं द्वितं त्रिविधानि हि आहुः बुधास्तत्त्ववितश्च ये सञ्चितानि भविष्यन्ति प्रारब्धानि तथा पुनः वर्माणानि देहेऽस्मिन् स्त्रैविध्यं कर्मणां किल ब्रह्मादीनां च सर्वेषां तद्वशत्वं नराधिप सुखं दुःखं जरा मृत्यु हर्ष शोकादयस्तथा कामक्रोधौ च लोभश्च सर्वे देह गता गुणाः दैवादीना च सर्वेषां प्रभवन्ति नराधिप रागद्वेष विकारा सर्व एवैते देहेन सह संगताः पूर्ववैरान योगेन स्नेहयोगेन वै पुनः उत्पत्तिः सर्वजन्तूनां विना कर्म न विद्यते कर्मणा प्रमते सूर्यः शशाङ्कक्षयरोगवान् कपाली च तथा रुद्रः कर्मणैव न संशयः अनादिनिधनं चैतत् कारणं कर्म विद्यते तेनेह शाश्वतं सर्वं जगत्स्थावरजङ्गमं नित्यानित्यविचारेऽत्र निमग्ना मुनयः सदा न जानन्ति किमेतद्वै नित्यं वा नित्यमेव च मायायां विद्यमानायां जगन्नित्यं प्रतीयते कार्याभावकथं वाच्यः कारणे सति सर्वथा कर्मबीजं ततो नित्यं चिन्तनीयं सदा बुधैः प्रमध्ये वै जगत्सर्वं राजन् कर्म नियन्त्रितं नानायोनिषु राजेन्द्र नानाधर्ममयेषु च इच्छया च भवेज्जन्म विष्णोरमिततेजसः युगे युगेष्वनेकायोनि च योनिषु तत्कथं त्यक्त्वा वैकुण्ठसंवासं सुखभोगाननेकशः विण्मूत्रं मन्दिरे वासं संस्तृतः कोऽपि वाञ्छति पुष्पावचय लीलां च जलकेलिं सुखासनं त्यक्त्वा गर्भगृहे वासं कोऽपि वाञ्छति बुद्धिमान् तूलिकां मृदुसंयुक्तां दिव्यां शय्यां विनिर्मितां त्यक्त्वा मुक्त्वा को नरके वासं मनसापि विचिन्तयेत् सिन्धुज अद्भुतभावानां रसं त्यक्त्वा सुदुस्त्यजं विण्मूत्ररसपानं च इच्छेन्मतिमान् नरः गर्भवासात् परो नास्ति नरको भुवनत्रये तत्पीडा च प्रकुर्वन्ति मुनयो दुस्तरं तपः हित्वा भोगं च राज्यं च वने यान्ति मनस्विनः यत्पीतास्तु विमूढात्मा कथं सेवितुमिच्छति गर्भे दुदन्ति कृमयो जठराग्नितपत् यतः वपासं वेष्टनं क्रूरं किं सुखं तत्र भूपते वरं कारागृहे वासो बन्धनं निकटैर्वरम् अल्पमात्रं क्षणं नैव गर्भवास क्वचिच्छुपः गर्भवासे महद्दुःखं तथा निस्सरणे दुःखं योनियन्त्रे अतिदारुणे बालभावे तथा दुःखं मूकाज्ञभावसंयुतं क्षुतृष्णावेदनाशक्तः परतन्त्रोऽधिकातरः क्षुतिते रुदिते बाले माता सिन्तातुरा तदा भेषजं पातुमिच्छन्ति ज्ञात्वा व्याधिव्यतां दृढां नानाविधानि दुःखानि बालभावे भवन्ति वै किं सुखं विबुधा दृष्ट्वा जन्म वाञ्छन्ति चेच्छया सङ्ग्रामममरैः सार्धं
सुखं त्यक्त्वा निरन्तरं कर्तुमिच्छे च को मूढः श्रमदं सुखनाशनं सर्वदैव नृपश्रेष्ठ सर्वे ब्रह्मादयसुरा कृतकर्मविपाकेन प्राप्नुवन्ति सुखम् तपसा दानयज्ञैश्च मानवश्चेन्द्रतां व्रजेत् क्षीणे पुण्येत शक्रोऽपि पतत्येव न संशयः रामावतारयोगेन देवा वानरतां गताः तथा कृष्णसहायार्थं देवा यादवतां गताः एवं युगे युगे विष्णुरवतारा अनेकशः करोति धर्मरक्षार्थं ब्रह्मणा प्रेरितो वृषं पुनर्पुनर्हरेरेवं नानायोनिषु पार्थिव अवतारा भवन्त्यन्ये रथचक्रवदद्भुताः दैत्यानां हननं कर्म कर्तव्यं हरिणा स्वयं अंशांशेन पृथिव्यां वै कृत्वा जन्म महात्मना तदहं सम्प्रवक्ष्यामि कृष्णजन्मकथां शुभां स एव भगवान् विष्णुरवतीर्णो यदोकुले कश्यपस्य मुनेरंशो वसुदेव प्रतापवान् गोवृद्धिरभवत् राजन् पूर्वशापानुभावतः कश्यपस्य च द्वे पत्न्यो शापादत्र महीपते अदितिसुरसा चैव मासतु पृथिवीपते देवकी रोहिणी चोभे भगिन्यौ परदर्शभ वरुणेन महान् चापो दत्तकोपादिति श्रुतं राजोवाच किं कृतं कश्यपेनागो येन शब्दो महान् ऋषिः सभार्य स कथं जातः तद्वतस्व महामते कथंच भगवान् विष्णुः तत्र जातोऽस्ति गोकुले वासी वैकुण्ठनिलये रमापतिरखण्डितः नितेशात् कस्य भगवान् वर्तते प्रभुरव्ययः नारायण स कथं सदनं त्यक्त्वा कर्मवानिव मानुषे करोति जननं कस्मादत्र मे संशयो महान् प्राप्य मानुषदेहं तु करोति च विटम्बनं भवान् नानाविधां तत्र मानुषे दुष्टजन्मनि कामक्रोधोमर्शोकौ वैरं प्रीतिश्च गर्हिचित् सुखं दुःखं भयं नृणां दैन्यं मार्जवमेव च दुष्कृतं सुकृतं चैव वचनं हननं तथा भूषणं चलनं तापो विमर्शश्च विकत्तनं लोभो तथा मोहः कपटशोचनं तथा एते चान्ये तथा भावा मानुष्ये सम्भवन्ति स कथं भगवान् विष्णुः त्यक्त्वा सुखमनश्वरम् किं सुखं मानुषं प्राप्य भुवि जन्म मुनीश्वर किं निमित्तं हरि साक्षात् गर्भवासं करोति वै गर्भदुःखं जन्म दुःखं बालभावे तथा पुनः यौवने कामजं दुःखं कार्हस्त्येति महत्तरं दुःखान् एतान् वाप्नोति मानुषे द्विजसत्तम गतं स भगवान् विष्णुरवतारान् पुनः पुनः प्राप्य रामावतारं हि हरिणा ब्रह्मयोनिना दुःखं महत्तरं प्राप्तं वनवासेति दारुणे सीता विरहजं दुःखं संग्रामच्च पुनः पुनः कान्तात् योगोप्यनेनैव मनुभूतो महात्मना तथा कृष्णावतारेऽपि जन्मरक्षागृहे पुनः गोकुले गमन कंसस्य हननं कष्टाद् द्वारकागमनं पुनः नाना संसारदुःखानि भुक्तवान् भगवान् कथं स्वेच्छाया कप्रतीक्षेत मुक्तो दुःखानि ज्ञानवान् संशयं चिन्ति सर्वज्ञ मम चित्तप्रशान्तये इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां चतुर्थस्कन्धे कर्मणो जन्माति कारणत्व निरूपणं नाम द्वितीयोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।